श्रीगणेशाय नमः। अथ श्री हनुमद्रक्षास्तोत्रम्। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः श्रुते। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः। स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः। करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान्। मध्यं पातु महातेजः नाभिं सागरलङ्घनः। रामदूतः कटे पातु सक्थिनी राक्षसेन्द्रजित्। ऊरू पुच्छबलः पातु भीमगर्वापहारकः। जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः। पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः। हनुमान् पातु मे कायं मकरध्वजजनमदः। एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायु सुखी पुत्रे बलवान् बुद्धिमान् भवेत्। सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं। वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं। तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं। कं कन्दर्पवश्यं कमलमनहरं शाकिनी कालरूपं। रं रामदूतं रणगजदमितं रावणच्छेददक्षं। बं बं बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं। मं मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां। हुं हुंकारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं। दं दीर्घरूपं धरकरशिखरं पातितं मेघनादम्। ॐ उच्चाटितं वै सकलभूतलं योगिनी वृन्दरूपं। छं क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं। क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं। कं कालदुष्टं जलनिधितरणं राक्षसानां विनाशे। दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं। राम ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते। देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं। त्वं वेदतत्त्वं बहुऋचयजुषं शामचाथर्वरूपं। कं कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान्। खं खड्गहस्तं झटिति भुवितले तोटितं नागपाशम्। ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम्। सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे। राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा। भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां। देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वं। प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः। शिरो मे हनुमान् पातु भालं पवननन्दनः। आञ्जनेयो दृशो पातु रामचन्द्रप्रियः श्रुते। घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः। जिह्वां मनोजवः पातु
कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटे पातु सक्थिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजनमदः एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायु सुखी पुत्रे बलवान् बुद्धिमान् भवेत् सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकिनी कालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुङ्कारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनी वृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुऋचयजुषं श्यामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशम् ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रं सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वं प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धाभक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियः श्रुते घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटे पातु सक्थिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च
सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजनमदः एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायु सुखी पुत्रे बलवान् बुद्धिमान् भवेत्। सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं शाकिनीकालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुंकारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुऋचयजुषं श्यामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशं ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रं सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वं प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियः श्रुते घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटे पातु शक्तिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजनमदः एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायु सुखी पुत्रे बलवान् बुद्धिमान् भवेत्। सं सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कन्दर्पवश्यं कमलमनहरं
शाकिनी कालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुं हुं हुंकारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभुवतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुऋचियजुषं श्यामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशं ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रं सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वं प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियः श्रुते घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटे पातु सक्थिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजनमदः एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायु सुखी पुत्रे बलवान् बुद्धिमान् भवेत् सं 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 सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कं कन्दर्पवश्यं कमलमनहरं शाकिनी कालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं शाकिनीनां हुं हुं हुंकारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभुवतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं
क्रमति च जलधिं ज्वालितं रक्षदुर्गम् क्षेम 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुरिचयजुषं शामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशम् ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् संग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वं प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियः श्रुते घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटे पातु सक्थिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजनमदः एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायु सुखी पुत्रे बलवान् बुद्धिमान् भवेत् सं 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 सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कं कन्दर्पवश्यं कमलमनहरं शाकिनी कालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुङ्कारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादम् ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनी वृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षेम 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुरिचयजुषं शामचाथर्वरूपं कं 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 कन्दने त्वं
ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशम् ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वं प्रणम्य श्रीगणेशं च श्रीरामं मारुतिं तथा रक्षामिमां पठेत् प्राज्ञः श्रद्धा भक्तिसमन्वितः शिरो मे हनुमान् पातु भालं पवननन्दनः आञ्जनेयो दृशो पातु रामचन्द्रप्रियः श्रुते घ्राणं पातु महावीरो मुखं लक्ष्मणप्राणदः जिह्वां मनोजवः पातु कण्ठं पातु जितेन्द्रियः स्कन्धौ महाबली पातु भुजौ सङ्कटमोचनः करौ विश्वम्भरः पातु हृदयं सर्वशक्तिमान् मध्यं पातु महातेजः नाभिं सागरलङ्घनः रामदूतः कटे पातु सक्थिनी राक्षसेन्द्रजित् ऊरू पुच्छबलः पातु भीमगर्वापहारकः जानुनी श्रीपदः पातु जङ्घे लङ्काप्रदाहकः पादौ श्रीरामभक्तश्च सूर्यमण्डलभक्षकः हनुमान् पातु मे कायं मकरध्वजजनमदः एतां रुद्रबलोपेतां रक्षां यः सुकृते पठेत् स दीर्घायु सुखी पुत्रे बलवान् बुद्धिमान् भवेत् सं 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 सिद्धनाथं प्रणमति चरणं वायुपुत्रं च रौद्रं वं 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 विश्वरूपं ह ह ह ह हसितं गर्जितं मेघछत्रं तं तं त्रैलोक्यनाथं तपति दिनकरं तं त्रिनेत्रस्वरूपं कं कं कन्दर्पवश्यं कमलमनहरं शाकिनी कालरूपं रं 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 रामदूतं रणगजदमितं रावणच्छेददक्षं बं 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 बालरूपं नतगिरिचरणं कम्पितं सूर्यबिम्बं मं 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 मन्त्रसिद्धिं कपिकुलतिलकं मर्दनं साकिनीनां हुं हुं हुङ्कारबीजं हनति हनुमन्तं हन्यते शत्रुसैन्यं दं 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 दीर्घरूपं धरकरशिखरं पातितं मेघनादं ॐ ॐ उच्चाटितं वै सकलभूतलं योगिनीवृन्दरूपं छं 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 क्षिप्रवेगं क्रमति च जलधिं ज्वालितं रक्षदुर्गं क्षें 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 क्षेमतत्त्वं धनुरुहकुलं मुच्यते बिम्बकारं कं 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 कालदुष्टं जलनिधितरणं राक्षसानां विनाशे दक्षं श्रेष्ठं कवीनां त्रिभुवनचरतां प्राणिनां प्राणरूपं राम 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 ह्रासतत्त्वं त्रिभुवनचरितं दैवतं सर्वभूते देवानां च त्रयाणां फणिभुवनधरं व्यापकं वायुरूपं त्वं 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 वेदतत्त्वं बहुरिचयजुषं श्यामचाथर्वरूपं कं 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 कन्दने त्वं ननु कमलतले राक्षसान् रौद्ररूपान् खं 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 खड्गहस्तं झटिति भुवितले तोटितं नागपाशम् ॐ ॐ ओङ्काररूपं त्रिभुवनपठितं वेदमन्त्राधिमन्त्रम् सङ्ग्रामे शत्रुमध्ये जलनिधितरणे व्याघ्रसिंहे च सर्पे राजद्वारे च मार्गे गिरिगुहविवरे चोषरे कन्दरे वा भूतप्रेतादियुक्ते ग्रहगणविषये शाकिनी डाकिनीनां देशे विस्फोटकानां ज्वरवमनशिरः पीडने नाशकस्त्वम्